श्री दुर्गा देवी ध्यानम्। जटाजूटसमायुक्ताम् अर्धेन्दुकृतशेखराम् लोचनत्रयसंयुक्ताम् पूर्णेन्दुसदृशाननाम् अतसी पुष्पवर्णाभाम् सुप्रतिष्ठाम् सुलोचनाम् नवयौवनसम्पन्नाम् सर्वाभरणभूषिताम् सुचारुदशनाम् तद्वत् पीनोन्नतपयोधराम् त्रिभङ्गस्थानसंस्थानाम् महिषासुरमर्दिनीम् मृणालायतसंस्पर्श दशबाहुसमन्विताम् त्रिशूलम् दक्षिणे ध्येयम् खड्गम् चक्रम् क्रमादधः तीक्ष्णबाणम् तथा शक्तिम् दक्षिणेन विचिन्तयेत् खेटकम् पूर्णचापम् च पाशमङ्कुशमेव च घण्टाम् वा परशुम् वापि वामतः सन्निवेशयेत् अधस्तान्महिषम् तद्वत् विशिरस्कम् प्रदर्शयेत् तिरच्छेदोद्भवम् तद्वत् दानवम् खड्गपाणिनम् हृदि शूलेन निर्भिन्नम् निर्यतन्त्रविभूषितम् रक्तारक्तीकृताङ्गम् च रक्तविस्फुरिते क्षणम् वेष्टितम् नागपाशेन भ्रुकुटीभीषणाननाम् सपाशवामहस्तेन धृतकेशम् च दुर्गया वमद्रुधिरवक्त्रम् च देव्याः सिंहम् प्रदर्शयेत् देव्यास्तु दक्षिणम् पादम् समम् सिंहोपरि स्थितम् किञ्चिदूर्ध्वम् तथा वामम् अङ्गुष्ठम् महिषोपरि प्रसन्नवदनाम् देवीम् सर्वकामफलप्रदाम् शत्रुक्षयकरीम् देवीम् दैत्यदानवदर्पहाम् स्तूयमानम् च तद्रूपम् अमरैः सन्निवेशयेत् उग्रचण्डा प्रचण्डा च चण्डोग्रा चण्डनायिका चण्डा चण्डवती चैव चण्डरूपातिचण्डिका आभिः शक्तिभिरष्टाभिः सततम् परिवेष्टिता।